स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः श्री विजय गणपति स्वामिने नमः। शर्करेण स्नपयामि। महेरणाय चक्षसे उशतीरिव मातरः आपो जनयथा जनः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वकुम्भसः श्री विजय गणपति स्वामिने नमः। ओम नमो भगवते रुद्राय। नमस्ते सुधन्वने बाहुभ्यां तते नमः। शिवाशरव्याया तवतयानो रुद्रमृडया तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः शिवाङ्गिर्त्रदाङ्कुरुमाहिगं सेः पुरुषं जगत् यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेडयेमहे उतैनं गोपादृशन्नदृशन्नुदहार्यः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम् अवतत्यधनुस्त्वगं सहस्राक्षसिते शुधे वेच्यन्धनुः कपर्दिना विशल्यो बाणवागुम् उता याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः नमस्ते अस्त्वायुधाय नातताय धृष्णवे परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषि पथीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवस्य हे गदां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागुंसद्भ्यो मुष्णदा नमो नमो सिमद्भ्यो नक्तञ्जरद्भ्यः प्रगृन्दानां पतये नमो नमो उष्णेषिणे गिरिचराय कुलुञ्चानां पतये नमो नम ईशमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधा भ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम निश्चयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः
नमः व्याधिनीभ्य विविध्यन्तेभ्यश्च वो नमो नममुगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमस्तेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च नम ईशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगैभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन् नमो गिरिशाय च सिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धन् नमो अग्र्याय च प्रथमाय च नम आशवे चाचिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो ज्ञाय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रव नम आसुषेणाय चाशुरधाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च कपतिने च नमः श्रुताय च श्रुतसेनाय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तेक्ष्णेशवे युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो द्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च भर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रि चातप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च काराय नमः कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय तरणाय च नमः आचार्याय च लाद्याय च नमः शिष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च जगपरेष्ठाय च नमो हृदयाय च निभेष्प्याय च नमः पाकुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय नमो लोप्याय चोलप्याय च नम ऊर्व्याय च शूर्म्याय च नमः पर्ण्याय च पर्णशत्याय च नमोपगुरमाणाय च भिघ्नते च आख्यदते च प्रख्यदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धजस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चना ममतु याते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं
मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते मनुरायजे पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानोर्भकं मानवुक्षन्तमुतमानवुक्षितं मानोऽवधेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितोऽवधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नौ तपोरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधितदेव ब्रूक्यथा च न शर्म यच्चद्विपरहा स्तु हि श्रुतङ्गर्तसदङ्युवानं मृगन्न भेममुपहत्नुभुक्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुष्वमेढ्भस्तोकायतनयाय मृडया मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचरपि नाकं बिभ्रदागहि यास्ते सहस्रगं हेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्रितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्रितिकण्ठादिवगो रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पदाम्पतिरक्षय आइलवृदा यव्युदः ये तीर्थानि प्रचरन्ति स्कावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुंसश्च ऋषो रुद्राविदस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दशप्राचैर्दश दक्षिणादश प्रदीचैर्दशोदीचैर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्द्विष्मो नो जम्भैर्धामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ य अप्सु य ओषधीषु यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय अस्तु ये ते सहस्रमैदं वाशा मृत्योमर्त्याय हन्तवे तानु यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थेन शुरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतिश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च नश्च मे पानश्च मे व्यानश्च मे शुच्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे ज्यैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्रिभिश्च मे क्रीडा च मे जातं च मे जनिष्यमाणं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपदं च मार्धं च मार्धिश्च मे क्लुप्तं च मे
लक्ष्यञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे शूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मार्तञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवा दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शोषा च मे सुदिनञ्च मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्भिश्च मे सपीतिश्च मे कृहिश्च मे वृष्टिश्च मे चैत्रञ्च म औद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मेऽन्नञ्च मे क्षुच्च मे व्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे मेणवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकदाश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुधश्च मवोषधयश्च मे कृष्टपच्यञ्च मे ग्राम्याश्च मे पशवा आरण्याश्च यज्ञेन कल्पन्तां भित्तञ्च मे वित्तिश्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे जौश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रश्च शुक्रश्च मे मन्थे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मर्तुग्रहाश्च मे तिग्राह्याश्च म इन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वश्च मे महेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीव्रतश्च मे हरियोजनश्च मे मे धिष्णयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मौपरवाश्च मे दिजमणे च मे द्रोणकलशश्च मे वायव्यान् च मे पूतभृच्च म आधमनीयश्च म नेध्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचदाश्च मे ववृधश्च मे स्वगाकारश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दितिश्च मे जौश्च मे शक्वरी रङ्गुलयोधिश्च मे यज्ञेन कल्पन्तां वृक्ष मे साम च मे यदुश्च मे दीक्षा च मे तपश्च मार्तुश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे वाच्च मे तुर्यौही च मे पष्ठवाच्च मे पष्टौही च म उक्षा च मे वशा च मर्षभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञे आं प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पता गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे विंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे
विपुंसरिश्च मे अष्टात्विपुंसरिश्च मे द्वात्रिपुंसश्च मे षट्त्रिपुंसश्च मे चत्वारिपुंसश्च मे चतुश्चत्वारिपुंसश्च मे अष्टाचत्वारिपुंसश्च मे च प्रसवश्चापि जश्च क्रतुश्च शुभश्च मूर्धा च व्यष्णियश्चान्त्याह्यनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च चगुंशद्विश्वे देवासोक्तवाचः पृथिवीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि देवेभ्यो वाचमुत्यासकंसो श्रोषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा पुरुष एवेदकुं सर्वम् उदामृतत्वस्येषानः एतावानस्य महिमा पादोऽस्य विश्वाभूतानि त्रिपादोर्ध्वउदैत्पुरुषः ततो विश्वन्यक्रामतु तस्मात् विराड जायत स जातोऽत्यरिच्यत यत्पुरुषेण हविषा वसन्तोऽस्यासीदाज्यो सप्तास्यादन्वृधयः देवा यद्यज्ञं तन्वानाः तञ्यज्ञं बर्हिषि प्रोक्षन्नो तेन देवा यजन्त तस्मात् यज्ञात् सर्वहुतः पशोगुस्तागुश्चक्रे वायव्यानो तस्मात् यज्ञात् सर्वहुतः छन्दागुं त्रिजज्ञिरे तस्मादश्वा जायन्त गावोह जज्ञिरे तस्मात् यत्पुरुषं यददुः मुखं किमस्य गो बाहु ब्राह्मणोऽस्य मुखमासीत् ऊरोदरस्य यद्वैश्यः चन्द्रमा मनसो जातः मुखादिन्द्रश्चाग्निश्च नाभ्या आसीदन्तरिक्षं पद्भ्यां भूमिर्दिशः श्रोत्रात् वेदाहमेतं पुरुषं महान्तं सर्वाणि रूपाणि विचित्य धीरः धाता पुरस्ताद्यमुदा जहार तमेवं विद्वानमृतैः भवति यज्ञेन यज्ञमयजन्त देवाः ते हनाकं महिमानः सजन्ते नारायणाय विद्महे वासुदेवाय धीमहि हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां तां आवह जातवेदो लक्ष्मीमनपगामिनीं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं कांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं चन्द्रां प्रभासां मिषसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदाराम् आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः उभयतुमान् देवसखः कीर्तिश्च मणिना सह क्षत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् गन्धद्वारान्दुराधरुषां नित्यपुष्टाङ्करीषिणीं मनसः काममाकूतिं वाचः सत्यमशीमहि कर्दमेन प्रजा भूता मयि सम्भव कर्दमा आपस्रजन्तु स्निग्धानि चिक्लीतव समे गृहे आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं आर्द्रां यक्करणीं यष्टिं पिङ्गळां पद्ममालिनीं तां आवह जातवेदो लक्ष्मीमनपगामिनीं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि ॐ भद्रं कर्णेभिः शृणुयाम देवाः
स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः ॐ शान्तिः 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 त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि अर्धं वच्मि अवत्वं माम् अवश्रोतारो अवधातारो अवपश्चात्तातु अवोत्तरात्तातु अवचोर्ध्वात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं प्रत्यक्षं ब्रह्मासि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्त्वैलयमेष्यति त्वं भूमिरापो नलो निलो नभः त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं शक्तित्रयात्मकः त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु परो अनुस्वारः परतरः तारेण रुद्धं गकारः पूर्वरूपम् अनुस्वारश्चान्त्यरूपं नारसन्धानं सैषा गणेश विद्या निजरत्गायत्री छन्दः ॐ गं गणपतये नमः तन्नो दन्तिः प्रचोदयात् रथं च वरदं हस्तैर्बिभ्राणं मोषगध्वजो रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् आविर्भूतं चतुष्ट्यादो प्रकृतेः पुरुषात् परो नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि अर्धं वच्मि अवत्वं माम् अवश्रोतारम् अवधातारम् अवानूचानमवशिष्यम् अवपुरस्तातु अवदक्षिणात्तातु अवाधरात्तातु त्वं वाङ्मयस्त्वं चिन्मयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्त्वैलयमेष्यति त्वं भूमिरापो नलो निलो नभः त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं शक्तित्रयात्मकः त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु परो अनुस्वारः परतरः तारेण रुद्धं गकारः पूर्वरूपम् अनुस्वारश्चान्त्यरूपं नारसन्धानं सैषा गणेश विद्या निजरत्गायत्री छन्दः ॐ गं गणपतये नमः तन्नो दन्तिः प्रचोदयात् रथं च वरदं हस्तैर्बिभ्राणं मोषगध्वजम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् आविर्भूतं चतुर्थ्यादो प्रकृतेः पुरुषात् परम् नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि अर्धं वच्मि अवत्वं माम् अवश्रोतारम् अवधातारम् अवानूचानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवाधरात्तात्
त्वं वाङ्मयस्त्वं चिन्मयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वै प्रच्येति त्वं चत्वारि वाक्पदानि त्वं देहत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं वाङ्योगिनो ध्यायन्ति नित्यम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अर्थेन्दुलसितम् एतत्तव मनुस्वरूपम् अकारो मध्यमरूपम् बिन्दुरुत्तररूपम् संहिता सन्धि गणकऋषिः श्रीमहागणपतिर्देवता एकदन्ताय विद्महे वक्रतुण्डाय धीमहि एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् एवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तातो अवपुरस्तातो अवोत्तरात्तातो अवदक्षिणात्तातो अवचोर्ध्वात्तातो अवाधरात्तातो सर्वतो पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति सर्वं जगदन्वै प्रच्येते त्वं भूमिरापो नलो निलो नभः आरिवाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाङ्योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं त्वं ब्रह्म भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अन्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकरुषेण चरुद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मोषगध्वजो रक्तौ लम्बोदरौ शूर्पकर्णकौ रक्तवाससं रक्तगन्धानुलेप्ताङ्गौ रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परं एवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय निवर्तमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तातो पुरस्तातो अवदक्षिणात्तातो अवचोर्ध्वात्तातो अवाधरात्तातो सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति सर्वं जगदन्वै प्रच्येते त्वं भूमिरापो वः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाङ्योगिनो सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तार
दम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं वेन्दोरोत्तररूपं नारसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकर्षयेन चरद्गायत्री श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते मोषगध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धानुलेप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृतेः पुरुषात्परं एवं ध्याय नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुज अवपश्चात्तातु अवपुरस्तातु अवोत्तरात्तातु अवदक्षिणात्तातु अवचोर्ध्वात्तातु अवाधरात्तातु सर्वतो मां पाहि पाहि समन्दातु त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमय अद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति सर्वं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपनतरहार्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपम् मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरोत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकरुषेण चिरत्गायत्री छन्दः श्री गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते मोषगध्वजो रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च तृतीयादो पुरुषात् परं एवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्ता श्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तातु अवपुरस्तातु अवोत्तरात्तातु अवदक्षिणात्तातु अवचोर्ध्वात्तातु अवाधरात्तातु सर्वतो मां पाहि पाहि समन्तात् त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति सर्वं जगदन्वै प्रत्येति आपो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् आन्त्यरूपं वेन्दुरोत्तररूपं नादस्सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकरुषेण चरद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजो रक्तं शोर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च तृतीयादो प्रकृतेः पुरुषात् परं एवं ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये
नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तातो आतो अवोत्तरात्तातो अवदक्षिणात्तातो अवजोर्ध्वात्तो वाधरत्तातो सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः नमे त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति नलो नीलो नभः त्वं चत्वारिमाक्वदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अरपरतरः अर्धेन्दुलसितं तारेण रुद्धं ये दत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यर् बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्तिः सैषा गणेशे विद्या गणकरुषेण चरुद्गायत्री चन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः तन्नो दन्ते प्रचोदयातु एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मोषगध्वजौ रक्तौ लम्बोदरं शोत्पकर्णकं रक्तगन्धारुणिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं चतुर्थ्यादो प्रकृतेः पुरुषात् परं एवं ध्यायते योन्नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीतये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यो अवपश्चात्तातो अवपुरस्तातो अवोत्तरात्तातो अवदक्षिणात्तातो अवचोर्ध्वात्तातो धरत्तेतु सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमे त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षम् त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति सर्वं जगदन्वै प्रच्येते त्वं भूमिरापो नभः त्वं चत्वारिमाक्वदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्मारपरतरः अर्धेन्दुलसितं तारेण रुद्धं ये तत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चात्यरूपं बिन्दुरुत्तररूपो नादसन्धानं संहिता सन्तिः सैषा गणेश विद्या गणकरुषेण चरुद्गायत्री छन्दः श्रीमहागणपतिर्देवता गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मोषगध्वजौ रक्तौ लम्बोदरं शोर्पकर्णकं रक्तवासं रक्तगन्धं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं चतुर्थ्यादो प्रकृतेः पुरुषात् परं एवं ध्याय नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वं मामवक्तारम् अवश्रोतारम् तारम् अवधातारम् अवानूचानमवशिष्योपश्चात्तातो अवपुरस्तातो अवोत्तरात्तातो अवदक्षिणात्तातो अवचोर्ध्वात्तातो अवाधरात्तातो सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं
प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं जगदन्वैलयमेष्यति सर्वं जगदन्वै प्रच्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायेति नित्यं त्वं ब्रह्मात्मम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरों गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरार्धेन्दुलसितं तारेण रुद्धम् एतत्तो गकारपूर्वरूपमकारो मध्यमरूपमनुस्वारश्च रूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकर्षेण चरुत्गायत्री छन्दः श्रीमः देवता ओं गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजौ रक्तौ लम्बोदरं शोर्पकर्णकौ रक्तवासं रक्तगन्धा नानकं पिनन्देवं जगत्कारणमच्युतम् आविर्भूतं च धृत्यादो प्रकृते पुरुषात् परं ये वञ्ध्यायति योन्नित्यं स योगी योगिनां वरः नमो व्रात एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् अर्थं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूजानमवशिष्यो अवपश्चात्तो पुरस्तातो वोत्तरा अवदक्षिणात्तातो वचोर्ध्वात्तातो अवाधरात्तातो सर्वतो मां पाहि पाहि तमन् त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदन्वत्तो जायते सर्वं जगदन्वत्तस्तिष्ठति सर्वं कैलयमेष्यति सर्वं जगदन्वै प्रच्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रया त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार आन्त्यरूपं बिन्दुरुत्तररूपं नारसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकर्षेण चरत्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजौ रक्तौ लम्बोदरं शोर्पकर्णकौ रक्तवासदौ रक्तगन्धानुलिप्ताङ्गौ भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात् परं एवं ध्यायति योन्नित्यम् नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ने ओं गणेभिस्तृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनोभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः कोशा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः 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 शान्ता साग्निना शान्ता सा मे शान्ता शुचगो शमयतु अन्तरिक्षगो शान्तं तद्वायुना शान्तं तन्मे शान्तगो शुचगो शमयतु जौष्या येन शान्ता सा मे शान्ता शुचगो शमयतु पृथिवी शान्तिरन्तरिक्षगो शान्तिर्जौष्यान्तिर्दिशः शान्तिरवान्तरदि आदित्यश्चान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरामश्चान्तिरोषधयश्चान्तिर्वनस्पतयश्चान्तिर्गौश्चान्तिरजा शान्तिपुरुषश्चान्तिर्ब्रह्म शान्तिर्शान्तिश्शान्तिरेव शान्तिश्शान्तिर्मे अस्तु शान्तिः तयाः ओ शान्त्या सर्व मह्यं विपदे च दुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एहक्रे चक्रे च द्रुते च लपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्त मामागोत्रे चक्रे च द्रुते च लपो मेधा
उदायुषा स्वायुषो दोषधीनागूरसेनोत्पत्यन्यस्य सुष्मेणोदस्थाममृतागुम् अनुदचक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरतो पश्य तं जेवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतं शृणवाम शरदशतं प्रब्रवाम शरदशतं श्याम शरदशतं जोक्यचोर्यन्दृशय उदगान् महतोर्णवात् बिभ्राजमानस्तरस्य मध्यात्मा वृषभो लोहिताक्षस् पश्चिन्मनसा पुनातो ब्रह्मणश्चोदन्यसि ब्रह्मण आणीस्तो ब्रह्मण आवपरमसि धारिते यं पृथिवी ब्रह्मण पृथिवीकुं सदेवाङ्ग्यदहं वेददहं धारयाणि मामद्वेदोऽधिविस्रसो मेधामनीषे मा विशदागुं समेते भूतस्य भव्य यै सर्वमायुरयाणि आभिर्गेर्भिर्यरतो नभो नमाप्याये हरिवो वर्धमानः यदा स्तोतृभ्यो महिगोत्र भूयिष्ठजोधते स्यामा ब्रह्मप्रावादिष्मदन्नो माहासीतु ॐ शान्तिः सन्त्वासञ्चामिरुषा प्रजामायुक्तनञ्च ॐ शान्तिः तच्छङ्ग्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तनः शञ्चतुष्पदे ॐ शान्तिः रुद्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामृतं वदिष्यामि सत्यं तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारो ॐ शान्तिः सहनाववतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विना आभिर्गेर्भिर्यरतो नवो नमाप्याये हरिवो वर्धमानः रुजासि भूयिश्च भाजोधते स्यामा ब्रह्मप्रावादिष्मदन्नो माहासीत् ॐ शान्तिः वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धं समर्पयामि अक्षतान् समर्पयामि बिल्व एवानो दोर्वे प्रतनु सहस्रेण शतेन च ॐ एकदन्ताय नमः ॐ गजकर्णकाय नमः ॐ विकटाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ गजाननाय नमः ॐ शूर्पकर्णाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ कुमारगुरवे नमः बलाय नमः वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्रीविजयगणपतिस्वामिने नमः बलाय नमः
बलप्रमथनाय नमः प्रत्यक्षदीपं दर्शयामि तरं शुद्धाचमनीयं समर्पयामि सर्वभूतरसो जातः चक्षुः सूर्यो अजायत वादिन्द्रश्चाग्निश्च प्राणवायुरजायत मनोन्मनाय नमः ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि घोरेभ्यो घोरे इदमासां विचक्षणं हविरासञ्जुहोतना यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत् णीवेतु पत्नी विश्वरूपा बृहति चित्रभानुः सा नो यज्ञस्य सुविते दधातु यथा जीवेम शरदः सवीराः रोहिणी देव्युदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमानः प्रजापतिं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञो शिवन्नक्षत्रं प्रियमस्य धाम आप्यायमानो बहुधा जनेषु रेतः प्रजाङ्गजमाने दधातु यत्ते नक्षत्रं मृगशीरुषमस्ति प्रियगो राजन् प्रियतमं प्रियाणां तस्मै ते सोम हविषा विधेम शन्न येधिद्विपदे शञ्चतुष्पदे दिशो न सर्वा अभयन्नोऽस्तु शिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिः परिपातु पश्चात् बाधेतान् द्वेषो अभयं कृणुताम् सुवीर्यस्य पदयस्यामा वेदाहमेतं पुरुषं महान्तो आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीविजयगणपतिस्वामिने नमः आनन्दकर्पूरसुन्दरदिव्यनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर जय बोलो गणेश महाराज की ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः रश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षफालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशविद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः मंत्रपुष्पांजलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि जातानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां अदेव शरणागतवत्सलान्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिपात्मप्रदक्षिणनमस्कारा समर्पयामि पुनः पूजांगत्वेन छत्रमाच्छादयामि चामराभ्यां वेदयामि नृत्यं दर्शयामि गीतं श्रावयामि अश्वानारोहयामि गजानारोहयामि समस्तराजोपचार भक्त्योपचार शिक्त्योपचार
योपचार भक्त्योपचार शक्त्योपचार पूजान् समर्पयामि यस्य स्मृत्या च नामोक्तितम पूजा क्रियाशून्योनं सम्पूर्णतां यार सद्यो वन्दे नमुच्चितं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देवा परिपूर्णं तदस्तु ते एतत्फलं गणपतिस्वामी अरविन्दार्पणम् अस्तु गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु तथास्तु धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु